Namaste everyone. Welcome to ICAM. In this video, we will see the recitation of chapter number 9. Om Shri Paramatmane Namaha Atha Navamodhyayaha Rajavidya Rajaguhya Yogaha Shri Bhagavanuvacha Idam Tute Guhyatamam Pravaksyamyanasuyave Jnanau Vijnanasahitam Yajñātva Mokshase Subhat Rajavidya Rajaguhyam Pavitramidamuttamam Pratyakshavagaman Dharmyam Susukham Kartumavyayam Ashraddhadanas Purushaः Dharmasyasya Parantap Nivartante Samsāratma Tatamidam Sarvam Tadavyaktamurtani Sarvam Tani Ahanti Nacha Matstani Bhutani Pashyame Yogamaishwaram Nacha Bhutstha Atma Bhuta Bhavanaha Yatha Kashasthitho Nityam Vayus Sarvatra Gomahan Tatha Sarvani Bhutani Matstani Tyupadharaya Sarvabhutani Kaunteya Prakriti Yanti Mamikam Kalpakshaye Punastani Kalpadau Visrujamyaham Prakritim Swamavashtabhyah Visrujami Punah Punaha Bhutagramamimam Kritsnam Avasham Prakritirvashat Nachamantani Karmani Nibadhnanti Dhananjaya Udasinavadasinam Asaktanteshu Karmasu Mayadhyachena Prakritihi Suyate Sacharacharam Ketunanena Kaunteya Jagad Viparivartate Avajananti Mam Modhaah Manushin Tanumasritam Param Bhavamajanantaha Mama Bhuta Maheshwaram Mogha Karmanaha Mogajnana Vichetasaha Rakshasi Masurim Chaiva Prakritim Mohinim Shritaha Mahatmanastu Mam Partha Daivim Prakritimasritaha Bhajantyananya Manasaha Jnātvā Bhūtādimavyayam Satatam Kirtayanto Mam Yatantascha Gridhau Vratāha Namasyantascha Mam Bhaktya Nityayukta Upasate Jnana Yajnena Chapyanye Yajanto Mam Upasate Ekatvena Prithaktvena Bahuda Vishvato Mukham Aham Kraturahai Yajnaha Swadhahamaham Mantro Hamahame Vajyam Ahamagniraham Hutam Pitahamasya Jagataha Mata Dhata Pitamahaha Vedyam Pavitramomkaraha Ritsamayajureva cha
गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपां यहमहौ वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्यमां सोमपाः पूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकौ विशालम् क्षीणे पुण्ये मर्त्यलोकौ विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम् येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च्यवन्ति ते अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च्यवन्ति ते याति देवौ व्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यञ्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः चित्तं भवति धर्मात्मा शाश्वच्छान्तिं निगच्छति चित्रं भवति धर्मात्मा शाश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजर्षयस्तथा
नित्यमसु कल्लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैष्यसि युक्त्वैवम् आत्मानं मत्परायणः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः।